ग पद्यशिक्षणम् पद्यम् अर्थात् श्लोकलेखकाः कवयः इति गद्यलेखकाः रचयितारः इति परिगम्यते। यथार्थतः कविताया कृते भावनाशक्तिः प्रधानास्ते। कवितायाः प्रधानं प्रयोजनमस्ति हृदयद्रवीकरणं, येन रसानुभूतिः इति व्यवद्यते। कविताशिक्षणे प्रधानं लक्ष्यं रसास्वादनमेव। रमणीयानि पदानि रमणीयक्रमे सामञ्जनमेव कविता भवेत्। श्लोकशिक्षणे सहृदयव्याख्याता एव व्यवहृतः स्यादध्यापकः। छात्रेषु समीचीनरसास्वादनयोग्यता विमर्शनात्मकदृष्टिश्च संवर्धनीयाः। श्लोके सुलभतया भावं सम्पादयितुं शक्यते। सामान्यवस्तूनि सन्निवेशः दृश्यानि च कविः भावनायां यदा भावितानि भवन्ति तदा रमणीयता गोचरीभूतानि भवन्ति। लेखकः यदा भावाविष्टः भवति तदा तस्य मुखात् निःसृतायां भाषायां कश्चन लयः स्यात्। सः लयः एव छन्द इति व्यवह्रियते। श्लोकस्य भावं गद्येऽपि वक्तुं शक्यते। काव्यं जीवितस्य व्याख्यानं भवति, समाजस्य दर्पणञ्च। मानवीयभावनानामभिव्यक्तिः हृदयाह्लादकरीत्या क्रियते। शब्दयोजना, वृत्तबन्धाः, अलङ्काराणां चमत्कारः, भावसौन्दर्य, रीतिवैचित्र्यं, रसनिर्भरता च काव्यमास्वादयोग्यं कुर्वन्ति। एवं काव्यशिक्षणं छात्राणां मानसिकविकासाय, कल्पनाशक्तेः, रचनात्मकप्रवृत्तेश्च विकासाय, सौन्दर्यानुभूतये च उपयुज्यते। अनेकैराचार्यैः काव्यलक्षणं बहुधा व्याख्यातं वर्तते। काव्यस्य परिभाषालक्षणानि वा। 1. वाक्यं रसात्मकं काव्यं विश्वनाथः। 2. रमणीयार्थप्रतिपादकः शब्दः काव्यं जगन्नाथः। 3. तददोषौ शब्दार्थों सगुणानवलङ्कृति पुनः क्वापि ममटः। 4. रीतिरात्मा काव्यस्य वामनः। 5. काव्यस्यात्मा ध्वनिः आनन्दवर्धनः। 6. क्षणे क्षणे यनवतामुपैति तदेव रूपं रमणीयतायाः कालिदासः। 7. वक्रोक्तिः काव्यजीवितं कुन्तकः। 8. काव्यं स्फुरदलङ्कारं गुणवदोषवर्जितम् अग्निपुराणम्। 9. इष्टार्थव्यवच्छिन्ना पदावली काव्यमिति दण्डी। 1-0 चिरन्तनसत्ये अभिव्यक्तजीवनस्य प्रतिच्छाया एव काव्यम्। 1-1 सर्वोत्तमक्रमे सर्वोत्तमशब्दमेव काव्यम्। इत्येतादृशानि प्राचीनकाव्यलक्षणानि कवितायाः प्रधानं प्रयोजनमस्ति हृदयद्रवीकरणं। रसानुभूतिकृते आदिकवेः वाल्मीकेः श्लोकः अवश्यं द्रष्टव्यः। यथा मा निषाद प्रतिष्ठां त्वमगमः शाश्वतीः समाः। यत्क्रौञ्चमिथुनादेकमवधीः काममोहितं, तमसा नदीतीरे व्याधः कश्चन क्रौञ्चमिथुनादेकमवधीत्। हृदयविदारकं तद्घटनां दृष्ट्वा वाल्मीकिः स्वीयामनुभूतिं श्लोकरूपेण व्यक्तीकृतवान्। अर्थात् शोकः श्लोकत्वमागतः एषानुभूतिरेव रसानुभूतिरिति कविता परिभाषायाम् उच्यते। ख पद्यशिक्षणस्योद्देश्यानि हि। 1. संस्कृतपद्यसाहित्ये अभिरुच्योत्पादनम्। 2. गतियतिलय भावाभिनयपुरसरं श्लोकपठने दक्षतोत्पादनम्। 3. पद्यगतसौन्दर्यास्वादने क्षमतोत्पादनम्। 4. रसानुभूतेः सम्पादनम्। 5. छन्दसः सम्बद्धज्ञानसम्पादनम्। 6. पद्यसम्बद्धकविमनोगत भावाविष्करणम्। 7. पद्यगतशिल्पज्ञानात्मकं सम्पादनम्। 8. रसालङ्कारध्वनिज्ञानसम्पादनम्। 9. सर्जनात्मकशक्तेः संवर्धनम्। 1-0 अनेकरसवतरश्लोकानां कण्ठस्थीकरणे प्रेरणादानम्। 1-1 विविधरीतीनां विवरणम्। 1-2 ऊहाशक्तेः कल्पनाशक्तेश्च संवर्धनम्। 1-3 शब्दभण्डारवृद्धिकरणम्। 1-4 उच्चारणज्ञाने दक्षतोत्पादनम्। 1-5 काव्यसौन्दर्यानुभूतिः। 1-6 उदात्तभावानां जीवनादर्शिनां च परिचयेन नैतिकविकासः। ग पद्यशिक्षणस्य प्रयोजनानि हि। श्लोकस्य शिक्षणात् पूर्वं किमर्थमेषः श्लोकः मया पाठ्यते इति आत्मानमुद्दिश्य प्रश्नः प्रष्टव्यः। तस्य प्रश्नस्य आत्मना यत् समाधानं दीयते तदेव तस्य श्लोकस्य शिक्षणलक्ष्यम्। गद्यशिक्षणस्य लक्ष्यमस्ति भाषाज्ञानसम्पादनं, भाषासामर्थ्यसम्पादनञ्चेति। किन्तु कविताशिक्षणे प्रधानं लक्ष्यं रसास्वादनमेव। रमणीयानां पदानां रमणीयक्रमे सामञ्जनमेव कविता भवेत्। कवितायां विद्यमानामेतां रमणीयतां पठित्वा आनन्दप्राप्तये छात्राणां सहायश्लोकशिक्षणं नाम केवलं कठिनपदानाम् अर्थकथनं नास्ति। श्लोकशिक्षणे सहृदयव्याख्याता एव व्यवहृतः स्यादध्यापकः। छात्रेषु समीचीनरसास्वादनयोग्यता विमर्शनात्मकदृष्टिश्च संवर्धनीयाः। एतानि कविताशिक्षणे मुख्योद्देश्यानि। काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये। सद्यः परनिर्वृतये कान्तासमेततयोपदेशयुजे। काव्यस्य प्रयोजनानि आचार्यममटः अकथयत्। काव्यं कीर्तये, धनप्राप्तये, व्यवहारज्ञानाय, अमङ्गलनाशाय,
सद्यः ब्रह्मानन्दप्राप्तये कान्तासदृशोपदेशाय च भवते। पाठकानां दृष्ट्या कवितायाः प्रधानप्रयोजनं लोकोत्तर आनन्दस्य प्राप्तिरस्ति, सः तं रससिक्तं कृत्वा सौन्दर्यानुभूति कारयते। काव्यं खलु नैतिकगुणानां विकासकारि सर्वोत्तमं साधनं वर्तते। घ पद्यशिक्षणे अध्यापकस्य कृते आवश्यकाः गुणाः। 1. संस्कृताध्यापकस्य कृते प्राचीनसाहित्ये विश्वासः आवश्यकः। 2. स्वविवेकेन तस्मिन् समये अर्थात् प्राचीनसाहित्यनिर्माणसमये आचारविशेषाः आसन्, तेषां विषये सद्विमर्शः करणीयः, कुविमर्शाः कदापि न करणीयाः। 3. कविमनोगतभावनाविषये, शैलीविषये, शब्दार्थसौन्दर्यविषये च छात्राणां दृष्टिः प्रदर्शनीयाः। 4. प्राचीनसाहित्याध्यापनसमये कुलमतवर्गधर्मनिरपेक्षः स्यात्। स्मृतिगतानां श्लोकानां शिक्षणविषये सङ्कुचितभावाः त्याज्याः संस्कृताध्यापकेन। आधुनिकं कालं मनसि निधाय स्मृतिगताः श्लोकाः नैव शिक्षणीया, यथा बुद्धिमस्तु नराः श्रेष्ठाः नरेषु ब्राह्मणाः स्मृता, वर्णत्रयस्य शुश्रूषां कुर्याच्छूद्रः प्रयत्नतः आदिमनु। 5. सन्दर्भे अस्मिन् अध्यापकस्य सहृदयता आवश्यकी। 6. गुणदोषनिरूपणं कुर्वन् गुणानां विषये एव दृष्टिप्रसारणम् उत्तमाध्यापकस्य कर्तव्यं भवति। न संस्कृतक्षेत्रे शिक्षणाय श्लोकपद्धतिः। 1. परम्परागतपद्धतिः, भाषानुवादविधिः। अध्यापकः स्वयम् आदर्शवाचनं, पदविभागम्, अन्वयं, प्रतिपदार्थं वदति स्म। श्लोके नानार्थान्, पर्यायपदानि, व्युत्पत्तयः, पूर्वगाथा, व्याकरणांशान्, अलङ्कारांश्च स्वयं वदति स्म। विधिरयम् अमनोवैज्ञानिक अस्ति, यतः अस्मिन् छात्राः निष्क्रियाः, अध्यापकाः सक्रियाः भवन्ति। यथा वसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नर अपराणि, तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। अध्यापकः उपर्युक्तश्लोकस्य वाचनं स्वयमेव अथवा छात्रैः कारयित्वा वासांसि जीर्णानि विहायादिशब्दानाम् अर्थं कथयित्वा स्वयमेव श्लोकस्य अर्थम् अनेन प्रकारेण कथयति यत् येन प्रकारेण जीर्णवस्त्राणि त्यक्त्वा मानवाः नवीनवस्त्राणि धारयन्ते, तद्वदेव आत्मा पुरातनं शरीरं त्यक्त्वा नवीनदेहे प्रविशते। परम्परागतविधेः गुणाः। 1. सन्धिगतानि पदानि शब्दस्वरूपज्ञानमावेद्यते। 2. अध्यापकः अर्थवन्तं श्लोकं पाठयेत्। 3. भाषाज्ञानसंवर्धनं भवेत्। 4. प्रतिपदस्य पूर्णज्ञानं सम्पाद्यते। परम्परागतविधेः दोषाः। 1. सौन्दर्यानुभूतिसम्पादनापेक्षया भाषाज्ञानसंवर्धनं भवति। 2. विना प्रस्तावनया श्लोकः पाठ्यते। 3. पठनकौशलस्य प्रामुख्यं न दीयते। 4. मनोवैज्ञानिकसिद्धान्तस्योपेक्षा। 5. रसानुभूतिः लुप्ता भवति। 2. दण्डान्वयपद्धतिः गद्यम् अन्वयं विना पाठयितुं शक्यते, पद्यन्तु न तथा। गद्ये कर्ता, कर्म, क्रिया च क्रमशः भवन्ति, पद्ये न तथा भवन्ति। भावावगाहनाय कर्तृकर्मक्रियादीनां कश्चन क्रमः आवश्यकः। ईदृशक्रमज्ञानाय अन्वय आवश्यकः। एतदर्थं श्लोके विद्यमानं प्रधानं वाक्यमन्वेषणीयम्। प्रधानवाक्यस्यान्वेषणानन्तरं कर्ता कर्मक्रियादीनां ज्ञानमावश्यकम्। तदनन्तरं क्रियाविशेषणानि अव्ययानि च योजनीयानि। एवं रीत्या कर्तृकर्मक्रियादीनां माध्यमेन यत्राध्यापनं भवति तत्र दण्डान्वयपद्धतिराश्रिता इति वक्तुं शक्यते। पद्यखण्डं पूर्णवाक्ये अर्थात् दण्डे बोधव्यः। यथा उष्ट्राणां विवाहेषु गीतं गायन्ति गर्दभाः, अन्यं प्रशंसन्ति अहोरूपमहोध्वनिः। अस्मिन् पद्ये कः कर्ता? गर्दभः। का क्रिया? गायन्ते, प्रशंसन्ते। किं कर्म? गीतम्। उष्ट्राणां विवाहेषु गर्दभाः गीतं गायन्ते तथा अहोरूपम् अहोध्वनिः इति कथित्वा अन्यं प्रशंसन्ते इति दण्डान्वयः। आद्ये विशेषणं योज्यं विशेष्यं तदनन्तरं तवाण्मूल्यप्रभृत्येवं पूर्वं दण्डान्वये भवेत्। अस्यां पद्धत्यां व्याकरणस्य प्रधानं स्थानमस्तीति। अत्र कर्ता कर्मक्रिया विशेषण विशेष्य प्रभृतीने उन्नतस्तरे विद्यमानाः छात्राः एव अनुस्मर्तुं प्रभवन्ते। अतः लघुबालकानां कृते समुचिता एषा प्रणाली। मनोवैज्ञानिकसिद्धान्तानुकूला प्रणाली। अस्याः पद्धत्याः गुणाः। 1. अर्थावगाहने क्लेशः न भवति। 2. विषयं सम्पूर्णरूपेण ज्ञातुं शक्यते। 3. श्लोकस्य भावावगाहनं सरलतया भवति। 4. उन्नतस्तरे एषा अत्यन्तोपयुक्ता इति। अस्याः पद्धत्याः दोषाः। 1. पद्धतिरेषा नीरसा। 2. प्राथमिक-माध्यमिकस्तरेषु एषा नैवोपयुज्यते। 3. छात्राणां स्वयं कृते प्राधान्यं न भवेत्। 4.
रसानुभूतिः सौन्दर्याभूत्याभावः। त्रीणि खण्डान्वयपद्धतिः खण्डान्वयपद्धत्याः नामान्तरमस्ति यत् प्रश्नोत्तरविधिरिते। दण्डान्वयपद्धति अपेक्षया एषा पद्धतिः उत्तमा अनया मनोरञ्जकतया प्रभावोत्पादकतया च कवितां शिक्षयितुं शक्यते। मनोविज्ञानसिद्धान्ताधारिता इति हेतोः छात्राः अपि अध्ययने आसक्तिं प्रदर्शयेयुरनया पद्धत्याः। एयं दण्डान्वयप्रणाल्याः विपरीततया स्यात्। अन्वयप्रबोधो खण्डान्वयस्य परिभाषा। कर्तृकर्मक्रियास्तावत् श्लोके योज्यास्ततः परं किं रूपं पुरस्कृत्य तृतीयादिविभक्तिः नियोजयेत्। ल्यबन्तञ्च तुमन्तञ्च क्तवान्तं कर्मविभूषितं। खण्डान्वये पुनः प्रश्नः पूर्वमन्ते प्रयोजयेत्। दण्डान्वये इव खण्डान्वये अपि प्रथमतया प्रधानं वाक्यमन्विष्टव्यं भवति। यदा प्रधानं वाक्यमन्विष्टं भवति प्रश्नानाम् एवं समाधानद्वारा वाक्यशेषांशस्य ज्ञानं सम्पादनीयम्। वाक्यशेषांशज्ञानाय पद्धत्यामुपयुक्तानां प्रश्नानाम् एवं उत्तरद्वारा कर्ता, कर्म, क्रिया, विशेषणम्, अव्ययम् इत्यादीनि निष्कासनीयानि। दण्डान्वयप्रणाल्यां प्रश्नाः व्याकरणाधारिताः भवन्ति, किन्तु अस्यां पद्धत्यां प्रश्नाः साहित्यमाधारीकृत्य भवन्ति। कर्तृसम्बद्धान् अंशान् छात्रेभ्यः निष्कासनाय कः, किं, केन, कस्मै, कस्मात्, कस्य इत्यादीनां सर्वनामशब्दानां माध्यमेन प्रश्नाः पृष्टयः भवेयुः। विशेषणानां ज्ञानाय कीदृशं, किं भूतं, कथं भूतम् इत्यादयः प्रश्नाः प्रष्टव्याः। क्रियाणां ज्ञानाय किं करोति, किं कृत्वा इत्यादयः प्रश्नाः प्रष्टव्याः। क्रियाविशेषणानां ज्ञानाय कुतः, कुत्र, कदा, कथं, किमर्थम् इति रीत्या प्रश्नाः प्रष्टव्याः। अस्यां पद्धत्यां प्रश्नोत्तराणां विशेषमहत्त्वं भवति। चयनीकृतप्रश्नानाम् एवं समाधानद्वारा श्लोकस्य भावं निष्कासयितुं शक्यते। खण्डान्वयप्रणाल्याः श्लोकशिक्षणे सूक्ष्मात् सूक्ष्मभावग्रहणं काव्यगत सौन्दर्यानुभूतिम् एवं च रसास्वादनं भविष्यन्ति। यथा विद्या ददाति विनयं विनयाद् याति पात्रतां, पात्रत्वाद् धनमाप्नोति धनाद् धर्मः ततः सुखम्। अत्र खण्डान्वयः प्रश्नाः। 1. विद्या किं ददाति, विनयम्। 2. विनयात् किं याते, पात्रताम्। 3. धनं कस्मात् आप्नोति, पात्रत्वात्। 4. धनात् कं याते, धर्मम्। 5. ततः परं किम् आप्नोति, सुखम्। श्लोकशिक्षणस्य एषा पद्धतिः मनोविज्ञानसिद्धान्तानुकूला स्यात्। अस्याः पद्धत्याः गुणाः। 1. अनया पद्धत्याः सरलतया प्रभावोत्पादकरीत्या च पाठं पाठयितुं शक्यते। 2. पद्धतिरेषा मनोविज्ञानसिद्धान्ताधारित अस्ति। 3. संस्कृतभाषामाध्यमेन श्लोकः पाठ्यते, फलतः संस्कृतभाषणे निपुणा भवेयुः छात्राः। 4. छात्राणां सर्जनात्मकशक्तिः विकसिता भवेत्। 5. प्रत्यक्षपद्धत्या पाठनं भवतीति हेतोः संस्कृतशिक्षणे पठने लेखने च दक्षाः भवेयुः छात्राः। 6. छात्राः अर्थान् भावान् च जानीयुः। 7. सौन्दर्यानुभूतिं रसानुभूतिं च सम्पादयितुं शक्यते। 8. सूक्ष्मातिसूक्ष्मभावाः ज्ञातुं शक्यन्ते। अस्याः पद्धत्याः दोषाः। 1. व्याकरणांशानां कृते अवकाशः नास्ति। 2. प्राथमिकस्तरे येषां नोपयोक्तमर्हते। 3. सर्वे छात्राः संस्कृतभाषायां समाधानानि दातुं न प्रभवन्ति। 4. आरम्भिकस्तरे अयं पद्धतिः कठिना भवितुमर्हति। 4. व्याख्यापद्धतिः संस्कृतक्षेत्रे पद्धतिरेषा अतीव प्राचीना, गद्यपद्यशिक्षणाय एमत्यन्तोपकृता भवति। अनया पद्धत्या पूर्णभावं सम्पादयितुं शक्यते। पदच्छेदः पदार्थोक्तिविग्रहो वाक्ययोजना, आक्षेप अथ समाधानं व्याख्यानं पञ्चधा स्मृतम्। कश्चन श्लोकः स्वीक्रियते चेत् श्लोकस्य पदविभागः, अन्वयः, क्रियापदज्ञानं, प्रातिपदिकार्थज्ञानं, शब्दज्ञानं, धातुज्ञानं, वचनज्ञानं, लिङ्गज्ञानं, प्रत्येकपदस्य साधुत्वासाधुत्वज्ञानं, प्रत्येकशब्दस्यान्तः इतरवचने, प्रत्येकलकारस्य सम्बद्धपुरुषस्येतरवचने, अपेक्षितशब्दस्य पूर्वगाथा, व्युत्पत्तिः, अपेक्षितशब्दस्य कोशज्ञानम् इत्यादयः अंशाः अत्र चर्चिताः भवन्ति। प्रतिपदस्यार्थकथनसमये समासविग्रहसन्धिविच्छेदः अलङ्कारभावरसोत्पत्तिविषया अस्यां पद्धत्यां चर्चिता भवन्ति। भावार्थस्य स्पष्टीकरणाय शब्दार्थः, वाक्यार्थश्च प्रतिपाद्यते। यथा शुश्रूषस्य गुरून्कुरु प्रेयसखीवृत्तिं सपत्नीजने, भर्तुर्विप्रकृतापि रोषणतया मा स्म प्रतीपं गमः। भूयिष्ठा भव दक्षिणा परिजने भाग्येष्वनुत्सेकिनी, यान्त्येवं गृहिणीपदं युवतयो वामाः कुलस्याधयः। प्रस्तुत अयं श्लोकः संस्कृतसाहित्यस्य देदीप्यमानकविकालिदासेन विरचितस्य अभिज्ञानशाकुन्तल
इत्यस्य नाटकस्य चतुर्थाङ्कात् उद्धृतः अस्ति। श्लोके अस्मिन् कालिदासः सामाजिकव्यवहारस्य सुन्दरं चित्रणमकरोत्। शकुन्तलायाः गमनसमये महर्षिकण्वः उपदिशते। तस्य अयमुपदेशः वधूजनाय गृहस्थाश्रमे सानन्दजीवनं व्यतीकरणाय प्रसिद्धः अस्ति। ते कथयते स्वश्वशुरादयः सेवनीयाः, सपत्नीभिः सह प्रेयसखीसदृशः व्यवहारः करणीयः, तिरस्कृतः अपि क्रोधात् स्वपत्युः प्रतिकूलं न गमनीयं, सेवकान् प्रति उदारता तथा स्वभाग्योपरि गर्वः न करणीयः, अनेन प्रकारेण आचरणीयाः तिस्रः गृहस्वामिन्यः पदं प्राप्नुवन्ते, तथा तद्विपरीताचरणीयः स्त्रियः कुलस्य कृते अभिशापतुल्याः भवन्ति। अस्याः पद्धत्याः गुणाः: 1. व्याकरणज्ञानसम्पादनं, 2. पदपदार्थज्ञानसम्पादनं, 3. पूर्वज्ञानगाथासम्पादनं, 4. व्याख्यापद्धत्याः सम्बद्धश्लोकभावः पूर्णतयावगाहनसम्पादनं, 5. भाषासम्बन्धी मार्मिकज्ञानसम्पादनं, 6. अनुप्रयोगज्ञानसम्पादनम्। अस्याः पद्धत्याः दोषाः: 1. छात्राः निष्क्रियाः भवेयुः, 2. इयम् अमनोवैज्ञानिकी पद्धतिः, 3. छात्राणां सर्जनात्मकाशक्तिः लुप्ता भवितुमर्हते, 5. गीतनाट्यपद्धतिः। अस्यां पद्धत्यां क्रीडानां कृते प्रामुख्यमधिकं भवति। वस्तुतः छात्राः क्रीडासु तत्परा भवन्ते, क्रीडासक्तः इति श्रीशङ्कराचार्यस्य वचनमेवात्र प्रमाणम्। अध्ययनं क्रीडाद्वारा भवति चेत् छात्राः अप्रयत्नेन अनायासेन विषयान् जानीयुः। ओग्लमाध्यमपाठशालासु प्राथमिकस्तरे क्रीडानां माध्यमेन अध्यापनं प्रचलते। तत्र बालगीतानि, अभिनयगीतानि, कथाकथनम् इत्यादि प्रक्रियाद्वारा अध्यापनं प्रचलते। गीतनाट्यपद्धत्या कृते मुकुन्दमाला, भजगोविन्दश्लोकाः, भोजप्रबन्धाश्लोकाः, चाटुश्लोकाः, प्रहेलिकाः, सुभाषितानि इत्यादयः अतीवोपकृताः भवन्ति। यथा नमामि नारायणपादपङ्कजं, करोमि नारायणपूजनं सदा, वदामि नारायण नाम निर्मलं, स्मरामि नारायणतत्त्वमव्ययम्, आगच्छ मार्जार् ममान्तिके त्वं गृहाण दुग्धं दधिशर्करान्वितम्, नोचेदहं दण्डबलेन शीघ्रं भग्नामि दन्तावलिमाशु पूर्णाम्। एवं रीत्या विद्यमानाः सरलाः श्लोकाः स्वीकरणीया अस्यां पद्धत्याम्। अस्याः पद्धत्याः उद्देश्यमिदमेवास्ति छात्राणां कृते शब्दजालपरिचयसम्पादनमेवेते। तालः, लयः, गतिः इत्यादीनां परिचयः अपि देयः। प्रायः अनुष्टुप्रश्लोकाः अत्र स्वीकरणीयाः स्युः। अस्याः पद्धत्याः गुणाः: 1. सहजापद्धतिरेषा, 2. अत्यधिकं शब्दजालं संवर्धयितुं शक्यते, 3. यथार्थतः सुलभतया विषयसङ्ग्रहणं कर्तुं शक्यते, 4. गीताभिनयेषु सक्रियता स्यात्, 5. सङ्गीतज्ञानमपि सम्पादयितुमवकाशः अस्ति। अस्याः पद्धत्याः दोषाः: 1. एषा पद्धति उन्नतस्तरे नोपयुक्ता भवेत्, 2. अध्यापकस्य गौरवं नोपलभ्यते, 3. सर्वानंशान् अनया पद्धत्याः बोधयितुं न शक्यते, 6. आकाङ्क्षापद्धतिः प्रत्येकं श्लोकं खण्डान्वयपद्धत्या अध्यापयितुं शक्यते। अस्यां पद्धत्यां श्लोके विद्यमानस्य प्रत्येकपदस्य परस्परं सम्बन्धः भवति। आदौ क्रियापदं किम् इति छात्रेभ्यः निष्कासनीयम्, क्रियापदनिष्कासनानन्तरं कर्ता निष्कासनीयः, तदनन्तरं कर्म निष्कासनीयम्, एवम् एकं क्रममाश्रित्य शब्दार्थाः निष्कासनीयाः। क्रियापदकेन्द्रतया भावावबोधनमेव आकाङ्क्षापद्धत्याः मुख्यम् उद्देश्यमस्ति। अनया पद्धत्या छात्रेषु आलोचनाशक्तिः, रचनाशक्तिः, भाषाज्ञानञ्च संवर्ध्यन्ते। दण्डान्वयखण्डान्वयोः सम्मिश्रणमत्र दृश्यते। दण्डान्वये कर्ता, कर्म, क्रिया इत्यादि क्रमः अस्ति। अत्र क्रिया, कर्ता, कर्म इति क्रमः आगच्छेत्। दण्डान्वयप्रणाल्यां प्रश्नाः व्याकरणमाश्रित्य मातृभाषायां स्युः। अत्र प्रश्नाः साहित्यमाश्रित्य संस्कृतभाषायां स्युः। अर्थात् खण्डान्वयप्रश्नाः सिद्धा सरलाः भवन्ति। खण्डान्वयप्रणाल्यां यः प्रश्नोत्तरक्रमः अस्ति सः अत्राश्रयते। एषा उन्नतस्तरे उपयुक्ता भवेत्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। प्रश्नः किं करोमि? उत्तरः लघुसिद्धान्तकौमुदीं। प्रश्नः किं कृत्वा लघुसिद्धान्तकौमुदीं करोमि? उत्तरः सरस्वतीं देवीं नत्वा। प्रश्नः कथं भूतां सरस्वतीं देवीं नत्वा? उत्तरः शुद्धां। प्रश्नः पुनः कथं भूतां? उत्तरः गुण्यां। प्रश्न कथं लघुसिद्धान्तकौमुदीं करोमि? उत्तरः पाणिनीयप्रवेशाय। अस्याः पद्धत्याः गुणाः: 1. छात्राः समग्रानंशान् जानीयुः, 2. छात्राणां सर्जनात्मकशक्तिः विकसिता भवेत्, 3. समग्रश्लोके अधिकारं सम्पादयेयुः,
चत्वारि प्रश्नोत्तरविधिः संस्कृतभाषायां भवेत्, ततः भाषणकौशले निपुणा भवेयुः छात्राः। 5 व्याकरणज्ञानमपि सम्यक्तया प्राप्नुयुः छात्राः। अस्याः पद्धत्याः दोषाः। 1 मनोविज्ञानसमर्थिता नास्ति अयं विधिः। 2 छात्रैः क्रियाणां कदाचित् प्रामुख्यं न दीयन्ते। 3 लघुस्तरे एषा नोपयुक्ता भवेत्। 7 आधुनिकप्रणाली अद्यतने काले विशिष्टप्रशिक्षण महाविद्यालयेषु माध्यमिक विद्यालयेषु च एषा प्रणाली आश्रयते। हर्वार्ड महोदयस्य पञ्चपद्यानुसारम् एषा अस्ति। नीतिश्लोकानां मुक्तकश्लोकानां च प्रतिवारं प्रस्तावना प्रश्नाः आलोच्य लेखनीयाः। प्रस्तावनागतैः प्रश्नैः यद् ज्ञानं सम्पद्यते तद् ज्ञानं पाठनीयपाठ्यांशेन सह योजनीयम्। विषयप्रस्तुतीकरणस्य पश्चात् अध्यापकः पाठ्यमानस्य श्लोकस्य आदर्शवाचनं कुर्यात्। तेनादर्शवाचनेन छात्राः स्थूलार्थं जानीयुः। श्लोके विद्यमानानि नूतनपदानि पाठप्रबन्धने विविध उदाहरणानि छात्रेभ्यः निष्कासनीयानि। छात्रैः अनुवाचनं कारयेत् अध्यापकः। अनेनानुवाचनेन छात्रेषु पठनकौशलं सम्पाद्यते। छात्रानुवाचने त्रुटयः सम्भवेयुः ताः इतरछात्राणां साहाय्येन श्यामफलकसाहाय्येन वा निवारयेद् अध्यापकः। ततः परं श्लोकस्य भावं सम्पादयेयुः। अत्र विविधदृश्यश्रव्यसाधनानि उपयुज्यन्ते। मध्ये मध्ये मूल्याङ्कनमपि भवेत्। पाठप्रबन्धनं छात्रमनः अनुगुणं स्यात्। निम्नकक्षासु सारकथनम् उच्चकक्षासु सारनिष्कासनं च स्यात्। मौनवाचनानन्तरं पाठिते श्लोके पुनरावृत्तिप्रश्नाः पृश्यः स्युः। ज्ञातांशस्य दृढीकरणाय नूतनज्ञानसम्पादनाय च गृहकार्यं देयात्। उन्मुखीकरणं, प्रदर्शनम्, अमूर्तीकरणं, सामान्यीकरणम्, अनुप्रयोगः इत्यादीनां 5 सोपानानां कृते अवकाशः प्रदेयः। सौन्दर्यानुभूतिः काव्यशिक्षणस्य प्रधानमुद्देश्यं भवति। रचनासौन्दर्यम्, अलङ्कारप्रयोगं, भावसौन्दर्यं च विशदीकृत्य अध्यापकः छात्रेषु भावुकतामुत्पादयेत्। शब्दयोजनायाः, अर्थप्रतिपादनस्य च वैशिष्ट्यं बोधयेत्। एवं विस्तृतव्याख्यानं कृत्वा अध्यापकः संक्षेपेण सारांशं कथयेत्। यथा चर्पटमञ्जरीतः क प्राथमिकस्तरे अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं। वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापण्डं। भज गोविन्दं। ख माध्यमिकस्तरे निन्दन्तु नीतिनिपुणाः यदि वास्तुवन्तु। लक्ष्मीः समाविशत् गच्छतु वा यथेष्टम्। अद्यैव वा मरणमस्तु युगान्तरे वा। न्यायात्पथः प्रविचलन्ति पदं न धीराः। ग उन्नतस्तरे लताकुञ्जगुञ्जन्मदवदलिपुञ्ज चपलयन् समालिङ्गनङ्गं दुततरमनङ्गं प्रवलयन्। मरुन्मन्दं मन्दं दलितमरविन्दं तरलयन् रजोवृन्दं विन्दत्किरति मकरन्दं दिशि दिशे। नियमितगतिकारणात् काव्यं तालमयं, तालमयकारणात् रागमयं भवते, रागमयकारणात् तत् काव्यं हृदयग्राह्यं भवते। गीत तथा अभिनयप्रणाली प्राथमिककक्षायां प्रयोगार्थं वर्तते। तत्र अर्थस्य प्रामुख्यं गौणं भवते।